శ్రీరుద్ర చమకం. ముందుగా ధ్యానం. ఓం ఆపాతాళ నభస్థలాంత భువన బ్రహ్మాండమావిస్ఫురత్ జ్యోతిస్ఫాటికలింగమౌళి విలసత్ పూర్ణేందువాంతామృతైః హస్తోకాప్లుతమేకమీశమనిశం రుద్రానువాకాञ्जपन् ధ్యాయే దీప్సితసిద్ధయే ధ్రువపదం విప్రోభిషిञ्चिच्छివం ब्रह्मांड व्याप्त देहा भसिता हिमरुचा भासमाना भुजंगैः कंठे कालाः कपर्दाः कलित शशिकलाश्चण्डकोदण्डहस्ताः रक्षा रुद्राक्षमाला सुललित वपुषः शाम्भव मूर्तिभेदाः रुद्रश्री रुद्रसूक्त प्रकटित विभवानः प्रयच्छन्तु सौख्यम्. శ్రీరుద్ర చమకం రెండవ అనువాకం. ज्येष्ठं च माधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वश्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे कृषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथं च म रुद्धं च मरुद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे. हरिः ओम्. क्षमा प्रार्थना. यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते. विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनातिरिक्तानि यत्किञ्चिदाभिर्गीर्भिरुदीरयेत् आभिर्गीर्भिर्यदतो न ओनमाप्याय हरिवो वर्धमानः. यदा स्तोतृभ्यो महिगोत्रा रुजासि भूयिष्ठभाजो अधत्ते स्याम ब्रह्म प्रावारिष्वदन्नो महासीत्. ओम शांति शांति शांति. हरिः ओम.